प्रधानमंत्री नरेंद्र मोदी अद्य वाराणस्यां मासपर्यन्तं प्रचाल्यमानं काशी तमिल संगमम सम्मेलनं समुद्घाटयिष्यति। काशी तमिल संगमम कार्यक्रमस्य उद्देश्यं तमिलनाडु काशी मध्ये प्राचीनतम सम्बन्धानाम् उत्सवायोजनम् अस्ति। सम्मेलनेन उत्तर दक्षिण भारतीय जनानां मध्ये सम्बन्धाः सुदृढाः भविष्यन्ति। प्रधानमंत्री नरेंद्र मोदी अद्य अरुणाचल प्रदेशस्य अथ उत्तर प्रदेशस्य यात्रायां भविष्यति। ईटानगरे सः प्रथमं ग्रीनफील्ड डोनीपोलो विमानपत्तनस्थलम् उद्घाटयिष्यति। कामेंग हाइड्रो पावर स्थात्रमपि राष्ट्राय समर्पयिष्यति। प्रधानमंत्री अद्य गुजरातस्य वलसाडे नैर्वाचनिक जनसभां सम्बोधयिष्यति। वापीस्थले चापि मार्गयात्रां समाचरिष्यति। ट्वीटालेखे प्रधानमंत्री उक्तवान् यत् गुजराते विहितं विकासमालक्ष्य भाजपादलाय अस्ति प्रबलं समर्थनं। विपक्षस्य गुजरात विरुद्धा कार्यसूचिः व्यापकरूपेण निरस्ता भविष्यति। उपराष्ट्रपतिः जगदीप धनखडवर्यः अद्य राजस्थानस्य यात्रायै गच्छति। झुंझुनू स्थलस्य खेतड़ी स्थले स्वामी विवेकानन्दस्य सन्देशयात्रायाः शुभारम्भं करिष्यति। अनेकासां परियोजनानां शुभारम्भं चापि करिष्यति। आतंकवादाय वित्तीय सहायता विरोधे आयोज्यमानमस्ति नो मनी फॉर टेरर इत्याख्यं तृतीयं मन्त्रिस्तरीयं सम्मेलनम्। अद्य केन्द्रीयः गृहमन्त्री अमितशाहः सम्मेलनस्य समापनसत्रे सहभागितां करिष्यति। शुक्रवासरे गृहमन्त्री उक्तवान् निस्सन्देहम् आतंकवादः वैश्विकशान्तेः सुरक्षायै च गम्भीरसमस्यात्वेन अस्ति। उत्तराखण्डस्य चमोलीस्थले भयावहा मार्गदुर्घटना 12 जनानां मृत्युः 5 जनाः च व्रणिताः जाताः। ऑस्ट्रेलिया दलम् इंग्लैंड दलं चान्तरा द्वितीया एकदिवसीया स्पर्धा अद्य सिडनी क्रीडाङ्गणे खेलिष्यते। इंग्लैंड दलस्य विरोधे ऑस्ट्रेलिया दलस्य विजयप्रयासः। प्रथमे द्वन्द्वे ऑस्ट्रेलिया दलेन इंग्लैंड वृन्दं 6 क्रीडकैः पराभूतम् आसीत्। अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे अथ वार्ताः। प्रधानमंत्री नरेंद्र मोदी अद्य वाराणसी नगरे काशी तमिल संगमम कार्यक्रमस्य उद्घाटनं विधास्यति। काशी तमिल संगमम कार्यक्रमस्य उद्देश्यं देशस्य महत्वपूर्णयोः तमिलनाडु काशीति शिक्षणपीठद्वयोः मध्ये शताब्दिपुरातनानां सम्बन्धानां नूतनरीत्या पुनः प्रतिष्ठापनम् अस्ति। एकमासं यावत् आयोज्यमानेन एतेन काशी तमिल संगमम कार्यक्रमेण उत्तर दक्षिण भारतस्य जनमध्ये सम्बन्धं सुदृढं भविष्यति। काशी तमिल सम्मेलनम् आलक्ष्य न केवलं वाराणस्याः अपि सम्पूर्ण राज्यस्य जनाः उत्सुकाः सन्ति। प्रशासनेन सर्वाः सज्जताः सम्पूरिताः सन्ति। तमिलनाडुः काशी च उभावपि देशस्य महत्वपूर्णे प्राचीन शिक्षाकेन्द्रे स्तः। कार्यक्रमस्य एतस्य उद्देश्यम् उभयोः क्षेत्रयोः विद्वांसः, दार्शनिकान्, व्यापारिणः, कलाकारान् च समेत्य समेषां क्षेत्राणां च परस्परं समायोजनं वर्तते। अथ स्वीय ज्ञान संस्कृति श्रेष्ठतमानं प्रथानां च विनिमयीकरणेन सह अनुभवानां विषये पारस्परिक मेलनमपि कार्यक्रमस्य उद्देश्येषु सम्मिलितं वर्तते। प्रधानमंत्री नरेंद्र मोदी अद्य वाराणस्यां मासपर्यन्तं प्रचाल्यमानं काशी तमिल संगमम इत्येतत् सम्मेलनं समुद्घाटयिष्यति। प्रधानमंत्री मोदी स्वीय ट्विटर तन्त्रमाध्यमेन तमिल संगमम इत्येतस्य कार्यक्रमस्य दृश्यश्रव्यचित्रं विनिमयीकृतवान्। स्वीय दृश्यश्रव्यपरक सन्देशे प्रधानमंत्री प्रोदीरितवान् यत् वाराणस्यां समायोक्ष्यमाण काशी तमिल संगमम कार्यक्रमे भागग्रहणाय अतीव उत्सुकः अस्मि। असौ ख्यापितवान् यत् एषः एतादृशः भव्यः ऐतिहासिकश्च अवसरः भविष्यति यत्र भारतीय सांस्कृतिक सम्बद्धता अथ तमिल भाषायाः सौन्दर्यस्य अभूतपूर्व संगमो दृग्गोचरीभूतो भविष्यति।
पूर्वोत्तरक्षेत्रे विकासं सुदृढं कर्तुं प्रधानमन्त्री नरेन्द्र मोदी अद्य अरुणाचलप्रदेशस्य यात्रायै गच्छति। ईटानगरे सः प्रथमं ग्रीनफील्ड डोनीपोलो विमानपत्तनस्थलस्य उद्घाटनं करिष्यति। डोनीपोलो विमानपत्तनस्थलं 40,600 कोटिरूप्यकाणां व्ययेन विकसितम् अस्ति। एतस्य निर्माणेन क्षेत्रे सम्पर्कसुविधा सुदृढा भविष्यति, अथ क्षेत्रमिदं व्यापारपर्यटनविकासदिशि सुदृढ सेतुरूपेण कार्यं करिष्यति। एतेन विमानपत्तननिर्माणेन अरुणाचलप्रदेशस्य आर्थिकविकासे अपि सहायता भविष्यति। अरुणाचलप्रदेशस्य प्रथमं ग्रीनफील्ड विमानपत्तनस्थलं 90,600 अधिके व्यापृते एकड़भूमिक्षेत्रे विकसितम् अस्ति। विमानपत्तनस्थलमिदं सकलऋतौ विमानसञ्चालनाय उपयुक्तम् अस्ति। विमानपत्तनस्थलम् एतत् एकम् आधुनिकं भवनम् अस्ति यद्धि ऊर्जा दक्षता, नवीकरणीय ऊर्जा संसाधनानां च पुनः चक्रीकरणं संवर्धयति। सहैव प्रधानमन्त्री ईटानगरे विकासपरियोजनानाम् उद्घाटनमपि विधास्यति। प्रधानमन्त्री 4,400 सम्मतं मेगावाट कॉमेंड हाइड्रो पावर्ड स्थानकं राष्ट्राय समर्पयिष्यति। अनया परियोजनया न केवलम् अरुणाचलप्रदेशे विद्युदापूर्तिः भविष्यति, परं महत्वपूर्णयोजनानां कृते अपि साहाय्यं प्राप्स्यते। एषा परियोजना अरुणाचलप्रदेशे आवश्यकतापराधिके विद्युदापूर्तिपरिचालने महत्वपूर्णा भविष्यति। प्रधानमन्त्री नरेन्द्र मोदी अद्य गुजरातस्य वलसाड स्थले निर्वाचनपरां जनसभां सम्बोधयिष्यति। एकस्मिन् ट्वीट सन्देशे प्रधानमन्त्री उक्तवान् यत् सम्पूर्णेऽपि गुजराते समग्र विकासकारणेन भारतीय जनता पार्टीति दलाय प्रबलं समर्थनम् अस्ति। सः उक्तवान् यत् विपक्षद्वारा गुजरातस्य विरोधे आचर्यमाणा कार्यसूचिः व्यापकरूपेण निरस्ता भविष्यति। उपराष्ट्रपतिः जगदीप धनखड़वर्यः अद्य राजस्थानस्य यात्रां विधास्यति। उपराष्ट्रपतिः जगदीप धनखड़वर्यः खेतड़ी स्थलात् विवेकानंद संदेशयात्रायै हरितपताकां दर्शयिष्यति। उपराष्ट्रपतिः खेतड़ी कॉपर कॉम्प्लेक्स इत्यत्र हिन्दुस्तान कॉपर लिमिटेड इत्येतस्य समवायस्य कार्यक्रमे सम्मिलितः भविष्यति। यात्रा असौ 800 किलोवाट मितां फोटोवोल्टिक परियोजनां समुद्घाटयिष्यति। उपराष्ट्रपति यात्रामभिलक्ष्य सर्वाः सज्जाः सम्पूरिताः। यात्रामेतामभिलक्ष्य आरक्षिबलानि राज्यप्रशासनं च पूर्णतया सतर्कतां विदधाति। सुरक्षासम्बद्धव्यवस्था सुदृढा कृतास्ति तत्र। गतदिने प्रधानमन्त्री श्री नरेन्द्र मोदी नवदेहल्याम् आतंकवाद सम्पोषक वित्तपोषणम् अवरोद्धुं तृतीयं मन्त्रिस्तरीयं सम्मेलनं सम्बोधितवान्। सम्मेलनमेतत् नो मनी फॉर टेरर अथ आतंकवादाय वित्तं न इति विषयं समाधृत्य समायोजितम् आसीत्। एतस्मिन् द्विदिवसीये सम्मेलने आतंकवाद पोषणपरं वित्तसाहाय्यम् अवरोद्धुं सम्भावितेषु उपायेषु विचारविमर्शः विधीयते। एतस्मिन् अवसरे स्वीय सम्बोधने प्रधानमन्त्री प्रोदीरितवान् यत् नैकेषां देशानां विदेशनीतिः आतङ्कसमर्थनपरा वर्तते। तत्र राजनीतिक वैचारिक वित्तीय सम्बद्धानि साहाय्यानि सम्मिलितानि सन्ति। प्रधानमन्त्री सबलं प्रोक्तवान् यत् आतङ्कवाद पोषणे साहाय्यकानाम् अभिज्ञानम् आवश्यकम् इति। It is well known that terrorist organizations get money through several sources. One source is state support. Certain countries support terrorism as part of their foreign policy. They offer political, ideological, and financial support to them. International organizations must not think that the absence of war means peace. Proxy wars are also dangerous and violent.
आतंकवादाय वित्तीय सहायता विरोधे आयोज्यमानमस्ति नो मनी फॉर टेरर इत्याख्यं तृतीयं मन्त्रिस्तरीयं सम्मेलनम्। अद्य केन्द्रीयः गृहमन्त्री अमितशाहः सम्मेलनस्य समापनसत्रे सहभागितां करिष्यति। केन्द्रीयः गृहमन्त्री अमितशाहः आतंकवादम् अवरोद्धुं गतदिने समायोजितं द्विदिवसीयं मन्त्रिस्तरीयं सम्मेलनं सम्बोधितवान्। एतस्मिन् अवसरे सः प्रोक्तवान् यत् वैश्विकस्तरे समेषां देशानाम् अर्थतन्त्राय आतंकवादः बहु हानिकारकः वर्तते, अथ आतंकवादम् अवरोद्धुं त्वरणं कार्यान्वयनम् अत्यावश्यकं वर्तते। अमितशाहः वित्तपोषणम् अतिगभीरत्वेन प्रख्यापयन् प्रोक्तवान् यत् न केनापि धर्मेण राष्ट्रियतया समूहेन वा आतंकवादस्य संयोजनं भवितव्यम्। लगातार हिंसा को अंजाम देने, युवाओं को रेडिकलाइज करने तथा वित्त संसाधन जुटाने के नए तरीके खोज रहे हैं। टेररिस्ट अपनी पहचान छिपाने के लिए और रेडिकल मटेरियल को फैलाने के लिए डार्क नेट का उपयोग कर रहे हैं। साथ ही क्रिप्टो करेंसी जैसे वर्चुअल एसेट्स का भी उपयोग बढ़ रहा है। हमें डार्क नेट पर चलने वाली इन गतिविधियों के पैटर्न को एनालिसिस कर समझना होगा और उसके उपाय भी ढूंढने होंगे। दुर्भाग्य से कुछ देश ऐसे भी हैं जो टेररिज्म से लड़ने के हमारे सामूहिक संकल्प को कमजोर करना या नष्ट करना चाहते हैं। उत्तराखण्डस्य चमोली जनपदे अतिभीषण मार्गदुर्घटनायां 12 जनाः कालकवलिताः अथ 5 जनाश्च व्रणिताः जाताः। मृतकेषु 10 पुरुषाः 2 महिले च सम्मिलिताः सन्ति। 12-जनवाहकं टाटा सूमो इति यानम् उपत्यकायां पतितं, येन उर्गमपल्ला जखोला मोटरमार्गे एषा दुर्घटना सञ्जाता। दुर्घटनायाः सूचनां सम्प्राप्ते सति जनपदप्रशासनम् आरक्षिबलानि च दुर्घटनास्थलं सम्प्राप्तानि। राज्यापत् प्रतिकारमोचनदलस्य साहाय्येन हताहताः चिकित्सालयेषु सम्प्रापिताः। मुख्यमंत्री पुष्कर सिंह धामे दुर्घटनायाः न्यायिक अन्वेषणाय निर्दिष्टवान्। मृतकानां परिजनेभ्यः 2 लक्षमित साहाय्यराशेः प्रदानं प्रशासनेन समुद्घोषितम्। केन्द्रीय संस्कृति मंत्रालयः संगीत नाटक अकादम्या सह सम्मिल्य विभिन्न सांस्कृतिक कार्यक्रमाणाम् आयोजनं करोति। एषः द्विदिनात्मकः कार्यक्रमः नवदिल्ल्याः इंडिया गेट स्थाने अद्य सायं आरप्स्यते। अत्र कार्यक्रमे कथक, चेन्दामेलं, मणिपुरी, ओडिशीं समेत्य नैकाः नृत्यविधाः प्रदर्शयिष्यन्ते। ऑस्ट्रेलिया दलम् इंग्लैंड दलं चान्तरा द्वितीया एकदिवसीया स्पर्धा अद्य सिडनी क्रीडाङ्गणे खेलिष्यते, यत्र इंग्लैंड दलस्य विरोधे ऑस्ट्रेलिया दलस्य विजयप्रयासः भविष्यति। अवधेयं यत् इतः पूर्वं खेलिते प्रथमे द्वन्द्वे ऑस्ट्रेलिया दलेन इंग्लैंड वृन्दं 6 क्रीडकैः पराभूतम् आसीत्। प्रियाः प्रेक्षकाः, ज्ञान विज्ञान संवलितस्य वार्तावलीति साप्ताहिक संस्कृत कार्यक्रमस्य प्रसारणम् अद्य सायं 6 वादने भविष्यति। कार्यक्रमस्य अस्य पुनः प्रसारणं श्वः 7:30 वादने भविष्यति। येन प्रेत्य सुखं वसे। अपि जानन्ति भवन्तः विश्वस्य महत्तमः कोशः कः इति? इदमेव ज्ञातुम् अद्य अहम् उपस्थितास्मि डेक्कन कॉलेज मानित विश्वविद्यालये। Pramana, the proof, is actually there in the texts. First of all, we have a long continuity in the text, successive texts of descriptions of that river. वार्तावली कार्यक्रमस्य प्रसारणं प्रति शनिवासरे सायंकाले 6 वादने अवश्यमेव अवलोकनीयम्। पुनः प्रसारणं च रविवासरे प्रातः 7:30 वादने अवश्यमेव अवलोकयन्तु। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।